हरि ओम् नमस्ते गणपतये त्वमेव प्रत्यक्षम् हरि ओं नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हृतम् वच्मि सत्यं वच्मि हव त्वम् माम् अववक्तारम् अवस्रोतारम् अवदातारम् अवधातारम् हवानूचामवशिष्यम् हवपश्चात्तात् हव पुरस्तात् हवोत्तरातात् हवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो माम् पाहि पाहि समन्तात् त्वम् वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वम् ब्रह्ममयः त्वम् सच्चिदानन्दात्वितीयोऽसि त्वम् प्रत्यक्षं ब्रह्मासि त्वम् ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदम् तत्

त्वां योगिनोऽध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वम् वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वरू गणादिं पूर्वमुच्चार्यवर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारे एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तिरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता शैषा गणेश विद्या गणकुषि निश्रुद्दगायत्री छंद गणपतिर्देता ओं गणपत नम एकंताय विमे वक्रतुंडा धीमह तन्नो दंति प्रचोदयात एक चतुर्हस्त पाशुमकोशारिण ह्रदम च वरदम हस्तर्बिभ्राणम मूषकध्वज रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धाणुदीप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् च सृष्टादौ प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगियोगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः हरे ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हृतं वच्मि सत्यं वच्मि हव त्वं माम् अववक्तारम् अवस्रोतारम् अवदातारम् अवधातारम् हवानूचामवशिष्यम् हवपश्चात्तात् हव पुरस्तात् हवोत्तरातात् हवदक्षिणातात् अव चोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः प्रमोदनमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दद्वितियोसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो ब्रह्मा विज्ञानमयोसि सर्वं जगदिदं तत्त्व

म् योगिनोऽध्यायन्ति नित्यम् त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्मा भूर्भुवस्वरूपम् गणादिम् पूर्वमुच्चार्यवर्णादिम् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेनुरुद्धं एतत्तवमणुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अणुस्वारश्चान्तिरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः शैषा गणेशविद्या गणकुरुषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ओ गन् गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशुमङ्कोशधारिणम् रदं च वरदं हस्तिर्बिभ्राणम् मूषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकम् रक्तवाससम् रक्तगन्धाणुदीप्ताङ्गम् रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृतेः पुरुषात्परम् एवम् ध्यायति यो नित्यं स योगियोगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओम् नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतम् वच्मि सत्यं वच्मि अवत्वम् माम् अववक्तारम् अवस्रोतारम् अवधातारम् अवधातारम् अवानूचामवशिष्यम् अवपश्चात्तात् हव पुरस्तात् अवोत्तरातात् अवदक्षिणात् अवचोर्ध्वातात् अवाधरातात धरातात सर्वतो माम पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्द त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत् सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमिषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापोन्नलो निलो नभः त्वं चत्वारि वाग्पदानि त्वं गुणत्रया

ब्रह्मा <ramhā> भूर्भुवस्वरूपम् गणादिम् पूर्वमूश्चार्यवर्णादिम् तदनन्तरम् अणुस्वारः परतरः अर्धेन्दुलसितम् तारेऽनुरुद्धम् एतत्तवमणुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अणुस्वारश्चान्तिरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः शैषा गणेशविद्यागणकुरुषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ॐ गन् गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कोषधारिणम् हरदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तबन्धाणुदीप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतञ्च सृष्टादौ प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगियोगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमतपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः